आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः असंवर्तको मन्येरनिलो धरणीधरः सुप्रसादप्रसन्नात्मा विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जन्मरुनारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्युतिः सिद्धार्थसिद्धसङ्कल्पः सिद्धिरसिद्धिसाधनः वृषा हि ऋषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टप्रकाशनः ओजस्तेजो द्युतिधरप्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुर्भवो भानु शशबिन्दुस्वरेश्वरः औषधम् जगतस्येतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नरः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिवद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रयुगनन्तयुध इष्टो विशिष्टशिष्टेश्च शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रथितप्राणो वासवानुजः अपान्विधिरधिष्ठानमप्रमत्तपरिष्ठितः स्कन्दस्कन्दधरो धूर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरशौरिर्गणेश्वरः अनुकूलशतावर्तः पद्मनिवेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भशरीरवृतः महर्धिरुद्धोरुद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिज्ञयः निक्षरो रोहितो मार्गो हेतुर्नामोदरः सः महीधरो महाभागो वेगवानमिताशनः उद्भवक्षोभनो देवः श्रीधर्मः परमेश्वरः करणम् कारणम् कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परब्धि परमस्पष्टः तुष्टः पुष्टशुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवक्रतुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुभदोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणो प्रमाणम् बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूर्धर्मयोगो महामखः नक्षत्रनिर्नक्षत्रे क्षमक्षामः समीहनः यज्ञयुज्यो महेजश्च क्रतुसत्सताम् गतिः सर्वदर्शी भूत्मात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृदः सुमुखः सूक्ष्मः सुघोषः सुपदः मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृतः वत्सलो वत्सलो वत्सी रत्नगर्भो धरेश्वरः धर्मगुप्धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः कवस्तिदेवि सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यपुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृतपः सोमः पुरुषोत्तमः विनयो जय सत्यसन्धो दाशारः सात्वदाम्पतिः जीवो विनयता साक्षी मुकुन्दो भृतविक्रमः अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महारस्वाभाव्यो नितामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः
श्रीपदश्रीदशाध्यक्षो महाशृङ्गकृतान्तकृत महावराहो गोविन्दशुषेण कनकाङ्गदे गुह्यो कवियोगहरो मुक्तशङ्करगदाधरः मेधाश्वाङ्गो हितकृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराष्ट्रो महामनाः भगवान् भगहानन्दी वनमाली हलायः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशो दारुणो द्रविणप्रदः दिवस्पृक्सर्वदृग्व्यासो वाचस्पतिरयोनिजः त्रिशामासामगः सामा निर्वाणं भेषजं विशुक सन्न्यासकृच्छमशान्तो निष्ठा शान्तिपरायण शुभाङ्गशान्तिदस्रष्टा कुमुदः कुवलेशयः मोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ते निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षः श्रीवासः श्रीपति श्रीमताम्बरः श्रीधश्रीश श्रीनिवासः श्रीनिधिः श्रीनिभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिर्छिन्नसंशयः उदीर्णः सर्वतश्चक्षुरणीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मादर्शतः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिहतः प्रद्युम्नो भितविक्रमः कालनेमिनिहावीरः शौरेशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेव कामपालः कामीकान्तकृतागमः अनिर्देश्य पूर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मे ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं सुधिस्तोतारणप्रियः पूर्णपूरयिता पुण्यपुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुनेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासश्रियामुनः भूतावासो वासुदेवः सर्वासुनिरयोनलः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्नित्यमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः एकोनैकः सवक्तः किं यत्तत्पदनमुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदे वीरः विषमः शून्यो धृताशीरचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृः सुमेधा मेधयो धन्यः सत्यमेधाधराधरः तेजो वृषो द्विविधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहो चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपाद समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गे जयन्तः सर्वविजये सुवर्णबिन्दुरक्षोभयः सर्वभागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निरः अमृताशोऽमृतोपः सर्वज्ञः सर्वतोमुखः सुलभः सुहृदः सिद्धः शत्रुजिश्चत्रुतापनः
न्यग्रोधो दुम्बरोऽश्वत्थश्चानूराग्निशूधनः सहस्राजी सप्तजिह्वा सप्तैधा सप्तवाहनः अमूर्तिर्नभोचिन्त्यो भयकृद्भयनाशनः अनुर्बृहत्कृशस्तूलो गुणवृन्निर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः भारवृद्धदितो योगी योगीशः सर्वकामदः आश्रमश्रमणक्षाम सुपर्णो वायुवाहनः धनुर्धनो धनुर्वेदो दण्डो दमयितातमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्वान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियाघोरप्रियपृथ्वीतिवर्धनः विहाय सकतिर्ज्योतिर्सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुर्भोक्ता सुखदो नैकजोग्रजः अनिर्विण्णः सदा महर्षे लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्ति नः स्वस्ति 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 दक्षिणः अरौधः कुण्डली चक्रे विक्रम्युर्निदशासनः शब्दादिकः शब्दसः शिशिरः शर्वरीकरः अक्रूरप्रेषदो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भुर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पः सप्रजागरः ऊर्ध्वगसत्पदाचार प्राणुरः प्रणवप्रणः प्रमाणम् प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वम् तत्त्वविदेकात्मा जन्ममृत्युजरादिकः ऊर्ध्वस्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञभृद्यज्ञी यज्ञभृग्यज्ञसाधनः यज्ञाङ्गकृद्यज्ञगुह्यमन्नमन्नादेव च आत्मयोनि स्वयं जातो वैधानः सामगायनः देवकी नन्दनः स्रष्टा यदेशः पापनाशनः शङ्खबृह्णन्तके चक्रे शारं धन्वा गदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः सर्वप्रहरणायुधो